ॐ नमो भगवते वासुदेवाय। नवमः स्कन्धः अथाष्टमोऽध्यायः। श्रीशुक उवाच हरितो रोहितसुतश्चम्पस्तस्माद्विनिर्मिता चम्पापुरीषु देवोतो विजयो यस्य चात्मजः भरुकस्तत्सुतस्तस्मात् वृकस्तस्यापि बाहुकः शौरिभिर्हितभूराजा सभार्यो वनमाविशत् वृद्धं तं पञ्चतां प्राप्तं महिष्यनुमरिष्यति और्वेण जानतात्मानं प्रजावन्तं निवारिता आज्ञायास्यै सपत्नीभिर्गरो दत्तोऽन्धसा सह तेनैव सञ्जातः सगराख्यो महायशाः सगरश्चक्रवर्त्यासीत् सागरो यत्सुतैः कृतः यस्तालजङ्घान् यवनान् छकान् हैहयबर्बरान् नावधेत् गुरुवाक्येन चक्रे विकृतवेषिणः मुण्डांश्मश्रुधरान् कांश्चिन् मुक्तकेशार्धमुण्डितान् अनन्तर्वाससः कांश्चिदबहिर्वाससोपरान् स्वस्वमेधैरयजत् सर्ववेदसुरात्मकम् और्वोपदिष्टयोगेन हरिमात्मानमीश्वरम् तस्योत्सृष्टं पशुं यज्ञे जहाराश्वं पुरन्दरः सुमत्यास्तनया दृप्ताः पितुरादेशकारिणः हयमन्वेषमाणास्ते समन्तान्यखनन्महीं प्रागुदीच्यां दिशि हयं ददृशुः कपिलान्तिके एष वाजिहरश्चौर आस्ते मीलितलोचनः हन्यतां पाप इति षष्टिसहस्रिणः उदायुधा अभिययुरुन्मिमेष तदा मुनिः स्वशरीराग्निना तावन् महेन्द्रहृतचेतसः महद्व्यतिक्रमहता भस्मसादभवन् क्षणात् न साधुवादो मुनिकोपभर्जिता नृपेन्द्रपुत्रा इति सत्वधामनि कथं तमोरो समयं विभाव्यते जगत्पवित्रात्मनिखेरजो भुवः यस्येरिता साङ्ख्यमयी दृढेहनौर्यया मुमुक्षुस्तरते दुरत्ययं भवार्णवं मृत्युपथं विपश्चितः परात्मभूतस्य कथं पृथङ्मतिः योऽसमञ्जस इत्युक्तः स केशिन्या नृपात्मजः तस्य पुत्रोऽंशुमान् पितामहहिते रतः असमञ्जस आत्मानं दर्शयन्नसमञ्जसं जातिस्मरः पुरा सङ्गाद् योगी योगाद्विचालितः आचरन् गर्हितं लोके ज्ञातीनां कर्म विप्रियं सरैवां क्रीडतो बालान् प्रास्यदुद्वेजयञ्जनम् एवं वृत्तः परित्यक्तः पित्रा स्नेहमपोह्य वै योगैश्वर्येण बालांस्तान् दर्शयित्वा ततो ययौ अयोध्यावासिनः सर्वे बालकान् पुनरागतान्
दृष्ट्वा विसिस्मिरे राजन् राजा चाप्यन्वतप्यत अंशुमांश्चोदितो राज्ञा तुरंगान्वेषणे ययौ पितृव्यखातानुपथं भस्मान्ति ददृशे हयाम् तत्रासीनं मुनिं वीक्ष्य कपिलाख्यमधोक्षजम् अस्तौत्समाहितमनाः प्राञ्जलिः प्रणतो महान् अंशुमानुवाच न पश्यति त्वां परमात्मनो जनो न बोध्यतेऽद्यापि समाधियुक्तिभिः कुतोपरेतस्य मनः शरीरधि विसर्गसृष्टा वयमप्रकाशाः ये देहभाजस्त्रिगुणप्रधाना गुणान् विपश्यन्त्युतवातमश्च यन्मायया मोहितचेतसस्ते विदुः स्वसंस्थं न बहिः प्रकाशाः तं त्वामहं ज्ञानघनं स्वभाव प्रध्वस्तमाया गुणभेदमोहैः सनन्दनाद्यैर्मुनिभिर्विभाव्यं कथं हि मूढः परिभावयामि प्रशान्तमाया गुणकर्मलिङ्ग मनामरूपं सदसद्विमुक्तं ज्ञानोपदेशाय गृहीतदेहं नमामहे त्वां पुरुषं पुराणम् त्वन्मायारचिते लोके वस्तुबुद्ध्या गृहादिषु भ्रमन्ति कामलोभेर्ष्या मोहविभ्रान्तचेतसः अद्य नः सर्वभूतात्मन् कामकर्मेन्द्रियाशयः मोहपाशो दृढश्छिन्नो भगवंस्तव दर्शनात्। श्रीशुक उवाच इत्थं गीतानुभावस्तं भगवान् कपिलो मुनिः अंशुमन्तमुवाचेद मनुगृह्य धिया नृप। श्रीभगवानुवाच अश्वोऽयं नीयतां वत्स पितामह पशुस्तव इमे च पितरो दग्धा गंगाम्भोर्हन्ति नेतरात्। तं परिक्रम्य शिरसा प्रसाद्य हयमानयत् सगरस्तेन पशुना क्रतुशेषं समापयत्। राज्यमंशुमतिन्यस्य निःस्पृहो मुक्तबन्धनः और्वोपदिष्टमार्गेण लेभे गतिमनुत्तमाम्। ओम जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां नवमस्कन्धे सगरोपाख्यानेष्टमोऽध्यायः। श्रीकृष्णार्पणमस्तु।